ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिम् द्वन्द्वातीतं गगनसदृशं तत् त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधिसाक्षीभूतम् भावातीतं त्रिगुणरहितम् ब्रह्म आत्मा भगवान् भक्ताः योगी ज्ञानिभिः यत् ब्रह्म इति व्यपदिश्यते ತದೇವ ಯೋಗಿಭಿಹಿ ಆತ್ಮ ಇತಿ ಭಗವಾನ್ ಭೈ ಭಗವಾಧೀಯತೆ ಜ್ಞಾನ ಸರ್ವದ ನೇತಿ ನೇತಿ ಇತಿ ವಿಚಾರ ಬ್ರಹ್ಮ ಎಷ್ಟೀವತ್ನತಿ एवं विचारकरणेन मनः स्थिरं भवति अनन्तरं मनोलयः भवति तदनन्तरं समाधिस्थितिः भवति तदा ब्रह्मज्ञानं लभ्यते ब्रह्मज्ञानिनः निश्चितज्ञानं ब्रह्मसत्यं जगन्मिथ्या इति किन्तु भक्ताः जगत् स्वप्नवत् इति न वदन्ति प्रत्युत एतज्जगत् भगवतः ऐश्वर्यम् इति वदन्ति आकाशः नक्षत्राणि चन्द्रः सूर्यः पर्वतः समुद्रः जीवाः जन्तवः इत्यादीनि सर्वाणि

हृदय मध्ये अस्ति अपि च बहिः अपि अस्ति सः सर्वत्र अस्ति इति वदन्ति भगवन् एव एतानि चतुर्विंशति तत्त्वानि जीवाः जगत् इति उत्तम भक्ताः भावयन्ति भक्तः शर्करां खादितु वहा शर्करा भवितुम न इच्छति सर्वे हसन्तसन्ति भक्तस्य भावः कीदृशः हे भगवन त्वं प्रभुः अहम् तव दासः त्वं माता अहम् तव शिशुः अपि च मम माता पिता च त्वं अहम् अंशः इति भक्तः अहं ब्रह्म इति वक्तुं न इच्छति योगी अपि परमात्मनः साक्षात्कारं प्राप्तुं यतते जीवात्मपरमात्मनोः ऐक्यमेव योगिनः लक्ष्यम् सः विषयवस्तुभ्यः मनः प्रत्याकृष्य तत् परमात्मनि स्थिरं कर्तुं यतते तदर्थमेव सः आदौ आदौ निर्जनप्रदेशं गत्वा स्थिरे आसने उपविश्य अनन्यमनस्कः सन् ध्यानं करोति चिन्तनं करोति परं सत्यं वस्तु एकमेव ತಸ್ಯ ನಾಮಾನಿ ಅನೇಕಾನಿ ಬ್ರಹ್ಮ ಭಗವಾನ್ ಪರಮಾತ್ಮ ಇತ್ಯೇತಾನಿ ತಸ್ಯ ಸತ್ಯ ಪರಮಾತ್ಮೇತ ಸತ್ಯವಸ್ತುನ ನಾನಗಿ ತತ್ ಬ್ರಹ್ಮವತ್ ಭಿ ವದಂತ ಯೋಗಿ ತತ್ परमात्मा इति वदन्ति महानौका कल्कत्तां प्रति गच्छन्ती अस्ति किन्तु ये महानौकायामुपविश्य परमहंसस्य दर्शनं कुर्वन्तः तस्य अमृतमयीं वाणीं शृण्वन्ति स्म तैः महानौका चलन्ती अस्ति इति नैव ज्ञातम् सुन्दरैः उद्यानैः देवालयैः च युक्तः दक्षिणेश्वरः दृष्ट्यै तिरो भवति स्म गङ्गानदी नदन्ती अस्ति तस्यां महान्तः तरङ्गाः जायमानाः सन्ति परन्तु कोऽपि भक्तः एतस्य बोधं न प्राप्नुवन्नस्ति ते मन्त्रमुग्धाः सन्तः हसन्मुखम् आनन्दमयं प्रेमानुरञ्जितनयनं प्रियदर्शनम् अद्भुतयोगिवर्यं परमहंसं पश्यन्तः सन्ति परमहंसः भगवन्तं विना अन्यत् किमपि न जानन्नस्ति तस्य मुखात् ज्ञानं प्रवहदेव अस्ति